नमः। भस्मं समर्पयामि। अक्षतान् ॐ अक्षातश्च श्रेष्ठा कुमुमार्ता सुशोभिता मया निवेदिता भक्ता गृहाणा परमेश्वर। ॐ साम्ब सदा शिवाय नमः। अक्षतान् समर्पयामि। पुष्पं पुष्पमाला देवजी। ना ना ना, हाँ नहीं आएगी। ॐ माल्यादिनी सुगन्धिनी माल्यादीनि मे प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यता। ॐ भगवती भवानी शङ्कराभ्यां नमः। पुष्पं पुष्पमालां समर्पयामि। बिल्वपत्राणि ॐ नमो बिल्विने च कवचिने च नमो वरविने च वरोधिने च नमः श्रुताय च श्रुतसेन्याय च नमो दुन्दुभ्याय च हनन्याय च। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रिगुणाकारं वीरन्महापसंहारं बिल्वपत्रं शिवार्पणा। त्रिहान् बिल्वपत्राणि पत्राणि सुपुष्पाणि महेश्वर सुगन्धिनी भवानीशा शिवा त्वं कुसुमप्रिया। शाखे बिल्वपत्रे च अशिद्रे कोमले शुभे पूजां करिष्यामि गृहाणा परमेश्वर। श्रीवृक्षामिदसम्भूतं शङ्करस्य सदा प्रियम् पवित्रं ते प्रयच्छामि बिल्वपत्रं सुरेश्वर। शाखे बिल्वपत्रे च कोमले अतिसुन्दरे पूजयामि विश्वेश्वर प्रसन्नो भव सर्वदा। अमृतोद्भव श्रीवृक्षं शङ्करस्य सदा प्रियम् ते शम्भो प्रयच्छामि बिल्वपत्रं सुरेश्वर। ॐ साम्ब सदा शिवाय नमः। बिल्वपत्रं समर्पयामि। कुर्वान् पुराण ॐ काण्डात् कालापरोहन्निवरुगः वरुपरियेवानो दुर्वे वदनु सहस्रेण शतेन च। सिन्दूरम् ॐ सिन्दोरिव प्राध्वने शोघनासो पातप्रमियापजन्निर्वाहितस्य दार अरुहो नवाजी काष्ठाविन्दन्नूर्मिभिः भिन्नमानः सिन्दूरं समर्पयामि। द्रव्यम् ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनं मारुवारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतात्। तत् अङ्गपूजा। ॐ ईशानाय नमः पादौ पूजयामि। ॐ शङ्कराय नमः सङ्गे पूजयामि। ॐ शूलपाणये नमः मुखो पूजयामि। ॐ शम्भवे नमः कटिं पूजयामि। ॐ शाशुम्भवे नमः गुह्यं पूजयामि। ॐ महादेवाय नमः नाभिं पूजयामि। ॐ विश्वकर्तरे नमः उदरं पूजयामि। ॐ सर्वतोमुखाय नमः पार्श्वे पूजयामि। ॐ स्थानवे नमः स्तनौ पूजयामि। ॐ नीलकण्ठाय नमः कण्ठं पूजयामि। ॐ शिवात्मने नमः मुखं पूजयामि। ॐ त्रिनेत्राय नमः नेत्रे पूजयामि। ॐ नागभूषणाय नमः शिरः पूजयामि। ॐ देवादिदेवाय नमः सर्वाङ्गं पूजयामि। ॐ अघोराय नमः। ॐ पशुपतये नमः। ॐ सारे नमः शिवाय उच्चारण करो। नमः। ॐ विरूपाय नमः। ॐ विश्वरूपाय नमः। ॐ त्र्यम्बकाय नमः। ॐ भैरवाय नमः। ॐ कपिर्दिने नमः। ॐ शूलपाणये। पाणने नमः ॐ ईशानाय नमः ॐ महेश्वराय नमः ॐ उमाये नमः ॐ शङ्करप्रियाय नमः ॐ पार्वत्यै नमः ॐ गौरजे नमः ॐ कालिये नमः ॐ कालिन्द्ये नमः ॐ कोडरे नमः ॐ विश्वदारिण्ये नमः ॐ हन्त्रा नमः ॐ हन्त्रे नमः ॐ गङ्गादिव्ये नमः ॐ गणपतये नमः ॐ कार्तिकाय नमः पुष्पदन्ताय नमः ॐ कपिर्धिने नमः ॐ भैरवाय नमः ॐ शूलपाणने नमः ॐ ईश्वराय नमः ॐ दण्डपाणने नमः ॐ नन्दिने नमः ॐ महाकालाय नमः ॐ भवाक्षितिमूर्तये नमः ॐ शरवाय जलमूर्तये नमः ॐ रुद्राय अग्निमूर्तये नमः रुद्राय वायुमूर्तये मूर्तये नमः भीमाय आकाशमूर्तये नमः पशुपतये जजमानमूर्तये नमः महादेवाय सोममूर्तये नमः ईशानाय सूर्यमूर्तये नमः मघौराय नमः पशुपतये नमः ॐ शर्वाय नमः विरूपाक्षाय नमः ॐ विश्वरूपिणे नमः ॐ त्र्यम्बकाय नमः ॐ कपर्दिने नमः ॐ भैरवाय नमः ॐ शूलपाणये नमः ॐ ईशानाय नमः ॐ महेश्वराय नमः। विनियोगः। ॐ अस्य श्री शिवा ॐ शिवसहस्रनाम स्तोत्रमन्त्रस्य नारायण ऋषि विष्णुछन्दः सदा शिवो देवता गौरी उमा शक्ति श्री साम्ब सदा शिवप्रीतये शिवसहस्रनामावली बिल्वपत्र शिवपूजने विनियोगः। प्रणाम करें। ॐ शान्ताकारं शिखिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुक्लवर्णं शुभाङ्गं गौरीकान्तं श्रीकरणं योगिविद्यानगमयं वन्दे शम्भो भवहरं सर्वलोकैकनाथ। ॐ भगवते भवानी शङ्कराभ्यां नमः। बोलिए शंकर भगवान की जय। नमः बोलेंगे सभी। ॐ स्थिराय नमः। ॐ स्थानवे नमः। ॐ प्रभवे नमः। ॐ भीमाय नमः। ॐ प्रवराय नमः। ॐ वरदाय नमः। ॐ पराय नमः। ॐ सर्वात्मने नमः। ॐ सर्वविख्याताय नमः। ॐ सर्वस्मै नमः। सर्वकराय नमः। ॐ भवाय नमः। ॐ जटिने नमः। ॐ चर्मिणे नमः। ॐ शिखण्डिने नमः। ॐ सर्वङ्गाय नमः। सर्वभावनाय हराय नमः। हरिण्याक्षाय नमः। सर्वभूतहराय नमः। ॐ भृतरे नमः। ॐ प्रभवे नमः। श्रीभृतये नमः। ॐ नियताय नमः। ॐ शाश्वताय नमः। ॐ ध्रुवाय नमः। शमशानवासिने नमः। ॐ भगवते नमः। केतराय नमः। गोचराय नमः। आनन्दाय नमः। बाधाय नमः। महाकर्मणे नमः। तपस्विने नमः। भूतभावनाय नमः। प्रसन्नाय नमः। लोकप्रजापतये नमः। महारूपाय नमः। महावक्त्राय नमः। त्रिकरूपाय नमः। महाजससे नमः। महात्मने नमः। भूतात्मने नमः। विश्वरूपाय नमः। महाहनवे नमः। लोकपालाय नमः। मन्त्रहितात्मने नमः। प्रसादाय नमः। महगर्भये नमः। पवित्राय नमः। महते नमः। नियमाय नमः। ॐ नियमाश्रिताय नमः। सर्वकर्मणे नमः। सर्वभूताय नमः। समाधाये नमः। समाधिकराय नमः। ॐ निधने नमः। सहस्राक्षाय नमः। विशालाक्षाय नमः। सोमाय नमः। नक्षत्रसाधकाय नमः। चन्द्राय नमः। सूर्याय नमः। क्षणये नमः। केतवे नमः। गृहाय नमः। गृहपतये नमः। पराय नमः। मत्रये नमः। ॐ मत्रनाय। शिवाय नमस्कर्तये भृगवर्णये भूमण्य अनधाय महातपसे गौरतपसे विधाय साधकाय संवत्सराय मन्त्राय प्रमाणाय परमतपसे योगिने योध्याय महाबीजाय महारेतसे महाबलाय स्वर्णरेतसे सर्वज्ञाय बीजाय बीजवाहनाय दंशवाहवे निमिषाय नीलकण्ठाय उमापदये विश्वरूपाय स्वश्रेष्ठाय पदवीराय अभदाय गणाय गणकर्त्रिये गणपतये दिगवाससे ओम कामाय नमः ओम मंत्रविदे नमः ओम परमाय नमः ओम मंत्राय नमः ओम संप्रभाकराय नमः ओम हराय नमः ओम कमंडलोदराय नमः ओम धन्विने नमः ओम बाणहस्ताय नमः ओम बाणहस्ताय नमः ओम कपालपते नमः ओम अश्विने नमः ओम शत्रुघ्ने नमः ओम खड्गिने नमः ओम पक्षिणे नमः ओम आयुधिने नमः ओम महते नमः ओम सर्वहस्ताय नमः ओम स्वरूपाय नमः ओम तेजसे नमः ओम तेजस्करणते नमः ओम उष्णीष्णे नमः ओम सुभद्राय नमः ओम उद्धराय नमः ओम विनताय नमः ओम दीर्घाय नमः ओम हरिकेशाय नमः ओम तीर्थाय नमः ओम कृष्णाय नमः ओम शृङ्गाररूपाय नमः ओम सिद्धार्थाय नमः ओम मङ्गलाय नमः ओम सर्वशुभकराय नमः ओम अजाय नमः ओम बहुरूपाय नमः ओम गन्धधारिणे नमः ओम गोवर्धने नमः ओम गोदर्भेशे नमः ओम दर्भलिङ्गाय नमः ओम दर्भशायिने नमः ओम नमस्थलाय नमः ओम वीरटाय नमः ओम चोरवासे नमः ओम रुद्राय नमः ओम सेनापते नमः ओम विभवे नमः ओम अश्चराय नमः ओम रत्कराय नमः ओम दिग्महानवे नमः ओम सुवर्चसे नमः ओम गजगणे नमः ओम दैत्यागणे नमः ओम कालाय नमः ओम लोकदात्री नमः ओम गुणाकराय नमः ओम सिंहसर्दूलरूपाय नमः ओम अतचर्मृताय नमः ओम कालयोगिने नमः ओम महानादाय नमः ओम सर्वकामाय नमः ओम चतुष्पदाय नमः ओम अमराय नमः ओम हेमाय नमः ओम हेमकराय नमः ओम आजज्ञसधारणे नमः ओम धरोत्माय नमः ओम लोहिताक्षाय नमः ओम महाक्षाय नमः ओम बीजाक्षाय नमः ओम विशारदाय नमः ओम सर्वकामदाय नमः ओम सर्वकामप्रसादाय नमः ओम सुबलाय नमः ओम बलरूपसे नमः ओम सङ्ग्रहाय नमः ओम निग्रहाय नमः ओम कर्तरे नमः ओम सच्चारण्यवासाय नमः ओम मुख्याय नमः ओम अमुख्याय नमः ओम देहाय नमः ओम काले नमः ओम सर्वकामवराय नमः ओम सर्वदाय नमः ओम सर्वतोमुखाय नमः ओम काशनिरूपाय नमः ओम निपातिने नमः ओम अवश्याय नमः ओम खगाय नमः ओम रुद्ररूपाय नमः ओम अंशवे नमः ओम आदित्याय नमः ओम बहुशमे नमः ओम सुवर्चस्ने नमः ओम वसुवेगाय नमः ओम महावेगाय नमः ओम मनोवेगाय नमः ओम निशाचराय नमः ओम सर्ववासिने नमः ओम श्रियावासिने नमः उपदेशकराय नमः ओम अकाराय नमः ओम मुनये नमः ओम आत्मनिर्मलाय नमः ओम समवाय नमः ओम सहस्रदाय नमः ओम वीक्षणे नमः ओम पक्षरूपाय नमः ओम आदित्याप्ताय नमः ओम विशाम्पतिः नमः ओम महादाय नमः ओम मदनाय नमः ओम कामाय नमः ओम अश्वथाय नमः ओम अर्थकराय नमः ओम यशसी नमः ओम वामदेवाय नमः। नमः। ॐ भामाय नमः। ॐ प्राची नमः। ॐ दक्षिणाय नमः। ॐ भामनाय नमः। ॐ सिद्धियोगिनी नमः। ॐ महाशाय नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धसाधकाय नमः। ॐ भिक्षवे नमः। ॐ भिक्षुरूपाय नमः। ॐ विपणाय नमः। ॐ ऋतवे नमः। ॐ अभ्याय नमः। ॐ महासेनाय नमः। ॐ विशाखाय नमः। ॐ षष्टिभागाय नमः। नमः नमः। ॐ वज्रहस्ताय नमः। ॐ विशङ्कुने नमः। ॐ चमोस्तम्भनाय नमः। ॐ वृतावृत्तराय नमः। ॐ ताराय नमः। ॐ माधवी नमः। ॐ मधुकुलोचनाय नमः। ॐ वचस्पत्याय नमः। ॐ वयसनाय नमः। ॐ आश्रम पूजिताय नमः। ॐ ब्रह्मचारिणे नमः। ॐ लाकचारिणे नमः। ॐ सबचारिणे नमः। ॐ विचारविधि नमः। ॐ ईशानाय नमः। ॐ ईश्वराय नमः। ॐ कालाय नमः। ॐ निशाचराणे नमः। ॐ विनाकृते नमः। ॐ निमितास्थाय नमः। ॐ निमिताय नमः। ॐ नन्दे नमः। ॐ नन्दिकराय नमः। ॐ हरये नमः। ॐ नन्दीश्वराय नमः। ॐ नन्दिने नमः। ॐ नन्दराय नमः। ॐ नटवर्धनाय नमः। ॐ भगहारिणे नमः। ॐ निहन्तरे नमः। ॐ कालाय नमः। ॐ ब्रह्मणे नमः। ॐ पितामहाय नमः। ॐ चतुर्मुखाय नमः। ॐ महालिङ्गाय नमः। ॐ चारुलिङ्गाय नमः। ॐ लिङ्गाध्यक्षाय नमः। ॐ सुराध्यक्षाय नमः। ॐ योगाध्यक्षाय नमः। ॐ युगावहाय नमः। ॐ बीजाध्यक्षाय नमः। ॐ बीजकर्त्रे नमः। ॐ आरतमुक्ताय नमः। ॐ वराय नमः। ॐ विदेशाय नमः। ॐ सङ्कल्पाय नमः। ॐ गौतमाय नमः। ॐ निशाकराय नमः। ॐ दम्बाय नमः। ॐ अदम्बाय नमः। ॐ वेदम्बाय ॐ वश्याय ॐ वञ्चितराय ॐ कलये ॐ लोकर्तरे ॐ पशुपतये ॐ महाकर्त्रे ॐ अनौषधाय ॐ अक्षराय ॐ परब्रह्मणे ॐ बलवते ॐ शकाय ॐ नीते ॐ अनीते ॐ शुद्धात्मने ॐ अन्याय ॐ शुद्धाय ॐ गतागताय ॐ बहुप्रसादाय ॐ सुवासनाय ॐ दर्पणाय ॐ अमित्रजिते ॐ वेदकराय ॐ मन्त्रकराय ॐ विदुषे ॐ समर्मर्दनाय ॐ महावेदनिवासिने ॐ महादोराय ॐ वंशिने ॐ कराय ॐ अग्निज्वलाय ॐ महाज्वलाय ॐ अधिध्रुम्राय ॐ हुताय ॐ हविषे ॐ कृष्णाय ॐ शङ्कराय ॐ गजस्विने ॐ धूमकेतनाय ॐ नीलाय ॐ अनङ्गुताय ॐ शोभनाय ॐ निहग्रहाय ॐ स्वस्तिदाय ॐ स्वस्तिभवाय ॐ भागिने ॐ भागकराय ॐ लघवे ॐ उत्सङ्गाय ॐ महाङ्गदाय ॐ महागर्भपराणाय ॐ कृष्णवर्णाय ॐ सुवर्णाय ॐ सर्वदेहिनमित्रताय ॐ महापदाय ॐ महाहस्ताय ॐ महाकयाय ॐ महायशसे ॐ महामूर्धने ॐ महामात्राय ॐ महानेत्राय ॐ निशाचलाय ॐ महन्तकाय ॐ महाकरणाय ॐ महोष्ठाय ॐ महाहण्वे ॐ महानाशाय ॐ महाकम्भवे ॐ महाधीवाय ॐ महाशंसमधि ॐ महावक्षसे ॐ महोरसकाय ॐ अन्तरात्मने मृगालयाय ॐ लम्बनाय ॐ लम्बितोष्ठाय ॐ महामयाय ॐ महोनियते ॐ महादन्ताय ॐ महासष्टाय ॐ महाजिह्वाय ॐ महामुखाय ॐ महानखाय ॐ महारोमिणे ॐ महाकेशाय ॐ महाजटाय ॐ प्रसन्नाय ॐ प्रसादाय ॐ प्रत्याय। ओम गिरिसाधनाय ओम स्नेहनाय ओम आसनीहाय ओम अजिताय ओम महामुनये ओम वृक्षाकराय ओम वृक्षकेतवे ओम अनलाय ओम वायुवाहनाय ओम निर्णे ओम मेरुधामिने ओम देवाधिपतिये ओम सर्वशीर्षाय ओम समास्याय ओम एकशासमितक्षणाय ओम योपादभुजाय ओम गुह्याय ओम प्रकाशाय ओम यंगमाय ओम मोगर्थाय ओम प्रसादाय ओम विगम्याय ओम सुदर्शनाय ओम उपकराय ओम प्रियाय ओम सर्वाय ओम कनकाय ओम कांचनसरसे ओम भावे।